वेदांत वाक्येषु सदा रमन्तः भिक्षान्नमात्रेण चतुष्टिमन्तः अशोकवन्तः करुणैकवन्तः कौपीनवन्तः खलु भाग्यवन्तः मूलन्तरः केवलमाश्रयन्तः पाणिद्वये भोक्तुममत्रयन्तः कन्थामपि स्त्रीम् इव कुत्सयन्तः कौपीनवन्तः खलु भाग्यवन्तः देहाभिमानं परिहृत्य दूरात् आत्मानमात्मन्यवलोकयन्तः अहर्निशं ब्रह्मणि ये रमन्तः कौपीनवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिमन्तः स्वशान्त सर्वेन्द्रियवृत्तिमन्तः नान्तं न मध्यं न बहिस्मरन्तः कौपीनवन्तः खलु भाग्यवन्तः पञ्चाक्षरं पावनमुच्चरन्तः पतिं पशूनां हृदि भावयन्तः भिक्षाशनादिक्षु परिभ्रमन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनवन्तः खलु भाग्यवन्तः।